सन्न्यासयोगाद्यनयः शुद्धसत्त्वाः ते ब्रह्मलोकेषु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे तत्रं विभावं परमेश्वरभूतयः पुण्डरीकं पुरमभ्यसग्रस्तम् तत्रामिदहं गगनं विशोकस्तस्मिन् यतन्तस्तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिहीनस्य यः परः स महेश्वरः शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति शतमानं भवति शतमानगुः शतमानं भवति शतायुः शतायुर्भवति शतमानगुः शतमानं भवति शतायुः शतमानमिति शतमानं भवति शतायुः शतायुर्भवति शतायुः पुरुषः शतायुर्भवति शतायुः पुरुषः शता